सर्वेषां नमस्कारः। प्रार्थनया आरम्भं कुर्मः। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। प्रणामाः। वयं गतवर्गेषु शान्तिमन्त्र अर्थविवेचनं मन्त्रार्थवर्गे अस्मिन् शान्तिमन्त्र अर्थविवेचनं कुर्वन्तः स्मः। तत्र विशिष्य अस्मिन् गत कक्ष्यापर्यन्तम् अस्माभिः शन्नो मित्रशं वरुणः इत्यस्य मन्त्रस्य पठनं कृतं, तस्य अर्थविवेचनं तत् कृतम्। अधुना वयं द्वितीयशान्तिमन्त्रं स्वीकुर्मः। स च मन्त्रः अत्यन्तं प्रसिद्धः, सर्वदा बहुत्र पठ्यमानः, अधुनापि शान्तिमन्त्रत्वेन मया पठितः। सहना भवतु इति अस्य मन्त्रस्य अर्थचिन्तनं कुर्मः। तत्र विशिष्य अयं मन्त्रः भोजनसमये पठ्यते, बहुत्र दृश्यते। सहना भवतु इति अयं मन्त्रः। किमयं मन्त्रः भोजनसमये शान्त्यर्थं पठनीयः उत कुत्र पठनीयः इत्यादि प्रश्नाः भवन्ति। तत्र तस्य प्रश्नस्यापि एकं निदानम् अस्ति, तत्र कारणम् अस्ति, तदपि वयं चिन्तयामः। परन्तु यथा पूर्वं निवेदितम्, एते सर्वेपि शान्तिमन्त्राः ये पठ्यन्ते विशिष्य वेदान्तपरम्परायां, उपनिषद अध्ययनपरम्परायां सामान्यतः अध्ययन आरम्भे शास्त्राध्ययन आरम्भे एतेषां पाठः क्रियते। अस्माकं दृष्ट्या तु केवलं शान्तिमन्त्रत्वेन यदा सम्प्रदाये वेदान्ताध्ययन आरम्भे एते शान्तिमन्त्राः भवन्ति। उपनिषत् ब्रह्मसूत्र भगवद्गीता आदीनाम् अध्ययनारम्भे अत्यन्तं शास्त्राध्ययनपरम्परायाम् एवं भवति। किञ्चित् वेदिक वेलनेस इत्यादि दृष्ट्या यदा चिन्त्यते, जीवने शान्तिः अपेक्षिता चेत् सामान्य सर्वेषु अंशेषु इन ऑल वॉक्स ऑफ लाइफ शान्तिः अपेक्षिता चेत् इतः के पाठाः अस्माभिः ग्रहीतुं शक्याः इत्यपि अस्माभिः सामान्यतः चिन्तयितुम् अपि शक्यते। तृतीयः एतन्मन्त्रविषये किमयं भोजनसमये पठितुं शक्यः अथवा तत्सन्दर्भे एव अस्ति वा इत्यपि अयं तृतीयः अंशः। तत्सर्वं यथोचितं वयं यदा भाष्यपुरस्सरं यदा अस्य अवलोकनं कुर्मः तदा सर्वं विस्पष्टं भविष्यति इति आशयः। अधुना साक्षादेव मन्त्रस्य विवेचनं वयं चिन्तयामः। तत्र प्रथमं एतद् गतमन्त्रस्यापि करणीयमासीत्। अस्मात् मन्त्रात् इमां पद्धतिं कुर्मः। पदच्छेदम् अहं सूचयामि, यतोहि पदच्छेदः यदि सम्यक् गृह्यते तदा तत्र कानि पदानि सन्ति, केषां पदानाम् अर्थविवेचनम् अस्माभिः क्रियते इति तत्र प्रतिपादनसौकर्यं प्रतिपत्तिसौकर्यम् अपि भवति उभयत्रापि। अतः पदच्छेदमपि वयं चिन्तयामः, यतोहि पदशः एव व्याख्यानमपि कृतमस्ति भाष्यकारैः सायणाचार्यैः। अतः तदपि पश्यामः। सः नौ अवतु, सः नौ भुनक्तु, सः वीर्यं करवावहै, तेजस्वी नौ अधीतम् अस्तु मा विद्विषावहै इति एवं तत्र पदच्छेदः। ओम शान्तिः शान्तिः शान्तिः, अत्रापि त्रिवारं शान्तिः पठ्यते। इदानीं झटित्येव वयं भाष्यं प्रविशामः। तत्र इदानीं सः इति अस्ति, सहना भवतु इति, सः इति पदमस्ति। तत्र
अयं स सकारोत्तर हकारः सः इति चेत् सः साकं सार्धं मिलित्वा इति तस्मिन् अर्थे अस्ति सः उभौ अवतु सः नौ इति पदमस्ति नौ नाम उभौ सो उभौ सः अवतु उभौ कः कौ इति चेत् अग्रे भाष्ये तत्सर्वं स्पष्टमस्ति शिष्याचार्यौ इत्येव अर्थः शिष्यः आचार्यश्च तौ एव अत्र उभौ द्वौ इति मिलित्वा इत्यर्थः युगपदेव इत्यर्थः मिलित्वा एव अवतु रक्षतु सः नाववतु इत्यत्र सः मिलित्वा एव उभौ शिष्याचार्यौ अवतु रक्षतु तन्नाम एतेनैव स्पष्टं भविष्यति तत्र अत्रैव अस्ति यथा अहम् उपदिष्टार्थम् इत्यस्ति गुरुः निरालस्यः इति तर्हि अहं शिष्यः गुरुः इति तर्हि शिष्याचार्ययोर्मध्ये एव अत्र विचारः शान्तिमन्त्रस्य तर्हि अध्ययनस्य आरम्भे एव सहना भवतु इति मन्त्रस्य प्रसक्तिः भोजनारम्भे न तदपि अग्रे स्पष्टं भविष्यति भोजनारम्भे न कर्तव्यम् इति न यतः सर्वत्र कर्तुं शक्यते विशिष्य अध्ययनारम्भे कर्तुं शक्यते कदाचित् भोजनारम्भे अपि कर्तुं शक्येत भवतु सः मिलित्वा एव रक्षणं करोतु इति तर्हि यत्र रक्षणम् अध्ययनकाले रक्षणं नाम किम् अवतु रक्षतु इति दत्तमस्ति तदेव आचार्यः सायणः विवृणोति तत्र उभयोः रक्षणम् इत्यस्ति गुरोः रक्षणं शिष्यस्य रक्षणं गुरोः रक्षणं तर्हि विभज्य वक्तव्यं गुरोः रक्षणं किं शिष्यस्य रक्षणं किम् इति विभज्य एव कथयति आचार्यः अपि यथा च अहम् उपदिष्टार्थम् अप्रतिपत्ति विप्रतिपत्ति रहितः गृह्णामि तथा रक्षणम् उपदेशकाले प्रार्थ्यते शिष्यदृष्ट्या रक्षणं नाम किम् अध्ययनकाले शिष्यस्य रक्षणं नाम तस्य अप्रतिपत्ति विप्रतिपत्ति राहित्यम् उपदिष्ट अर्थस्य विषये यः विचारः पाठ्यते उपदिश्यमानः भवति यत् शास्त्रं पाठ्यते यः विचारः पाठ्यते स च विचारः अप्रतिपत्तिरहिततया गृहीतव्यः अप्रतिपत्तिरहिततया गृहीतव्यः प्रतिपत्तिः ज्ञान ज्ञानम् अप्रतिपत्ति नाम अंडरस्टैंडिंग इति उचितं पदं प्रतिपत्तिः इदं प्रतिपद्यते वा भवान् इति चेत् भवान् अवगच्छति वा इत्यर्थः अप्रतिपत्तिः नाम तत्र लैक ऑफ कॉम्प्रिहेंशन इति प्रतिपत्तिः कॉम्प्रिहेंशन अंडरस्टैंडिंग अप्रतिपत्तिः नाम लैक ऑफ कॉम्प्रिहेंशन तर्हि यदा पाठ्यमानं भवति माइंड शुड नॉट गो ब्लैंक नाम यथा यद् उच्यते तत् साक्षात् गृहीतव्यम् इट शुड नॉट लूज आउट व्हाट हैज बीन टॉट तत्र कठोपनिषदि सचापि तत् प्रत्यवदद् यथोक्तम् अथास्य मृत्युः पुनरेवाह तुष्टः इति तत्र न कठोपनिषदि द्वितीयं वरं पृच्छति नचिकेताः यमं नाम नाचिकेत अग्निचयनं पाठयतु येन अहं वा मम सन्ततिः वा मम सकाशात् ये इदम् अग्निचयनं यज्ञविषये जानन्ति जनाः तेपि स्वर्गं प्राप्नुयुः तादृशम् एकं यज्ञानुष्ठानं पाठयतु इति नचिकेताः यमं पृच्छति तदा सः या इष्टका यावतीर्वा यथा वा इत्यादि रूपेण कथं तत्र चयनादिकं कर्तव्यं यज्ञक्रिया कथं करणीया इति समग्रां प्रक्रियां जटिलां प्रक्रियां विवृणोति यमः तत् कथं गृह्णाति नचिकेताः इति चेत् सचापि तत् प्रत्यवदद् यथोक्तम् यथा यमः प्रतिपादितवान् तथा संपूर्णतया एकम् अक्षरमपि अविहाय नचिकेताः प्रत्यवदत्
नाम गुरवे निवेदितवान् पश्यतु एवमेवं भवता उक्तमस्ति दीस् आर् आल् द थिङ्ग्स् दट् यु हव् टोल्ड् इति समग्रां प्रक्रियां सः विवृतवान् यथा यमः उक्तवान् अथास्य मृत्युः पुनरेवाह तुष्टः शिष्य एतदेव एषा एव सम्पूर्णा प्रतिपत्तिः इति उच्यते अत्र अप्रतिपत्तिराहित्यं दृश्यते नाम complete understanding not a single step syllable or a procedure was missed out अतः अप्रतिपत्तिराहित्यम् ईदृशम् अप्रतिपत्तिराहित्यमेव शिष्यस्य रक्षणम् इति एकः अंशः अनन्तरं यमः सन्तुष्टः भूत्वा शृङ्कां चेमाम् अनेकरूपां गृहाण इति नचिकेतसे सः स्वस्य एकां मालाम् अद्भुतां मालां सः दत्तवान् स्वर्णमयीं मालां नाम शिष्यस्य प्रतिपत्तिः गुरुः कथं तुष्टः भवति इति चेत् यदुच्यते यथा उच्यते तथैव प्रथमं प्रश्नान् प्रष्टुमर्हति ततः पूर्वं यदुक्तं तत् सम्यक् ग्रहीतव्यं तत् गृह्णाति चेत् तत् शिष्यस्य रक्षणं तत् अत्यन्तं नाम न केवलं शिष्यस्य रक्षणं परम्परायाः अपि रक्षणं भवति तदर्थं खलु अस्माकं परम्परा अनूचान परम्परा श्रुति परम्परा यदुक्तं तत् प्रथमं यथावत् ग्रहीतव्यम् इति अतः in learning first kind of grasping is very important tat pratipatti grasping and understanding tat ekam and then विप्रतिपत्ति रहितः अपि भवेत् इति विप्रतिपत्तिः नाम विरुद्धा प्रतिपत्तिः यदुच्यते तद् विरुद्धमेव अवगच्छति इति चेत् तदपि न भवेत् सो अप्रतिपत्ति विप्रतिपत्ति रहितः गृह्णामि शिष्यः यदा कक्ष्यां प्रविशति गुरोः मुखात् विषयान् शृणोति तस्य कीदृश बुद्धिसामर्थ्यम् अपेक्षितम् अप्रतिपत्ति विप्रतिपत्ति रहित ग्रहणम् अपेक्षितम् तदेन एषः प्लस इति वदति चेत् अहं माइनस इति अवगच्छामि चेत् सा विप्रतिपत्तिः विरुद्धा प्रतिपत्तिः कदाचित् किं भवति शास्त्रेषु पूर्वपक्षः सिद्धान्तः इति भवति नानाविध शास्त्रेषु विवेचनं क्रियते शिष्यः किं करोति पूर्वपक्षमेव सम्यक् गृह्णाति तदेव परमत्वेन गृह्णाति सिद्धान्तं त्यजति चेत् सा विप्रतिपत्तिः विरुद्धा प्रतिपत्तिः यदेव बोधयितुम् इष्टं तस्य पूर्वपक्षमेव सम्यक् गृह्णाति चेत् तन्न भवेत् इति अतः यः सिद्धान्तः यः उत्तरपक्षः तदपि सम्यक् ग्रहीतव्यम् अतः अप्रतिपत्ति विप्रतिपत्ति रहितः गृह्णामि तद् शिष्यस्य रक्षणम् इति तर्हि गुरोः रक्षणं किम् अत्र बहु समीचीनमस्ति अत्र यथा गुरुः निरालस्यः उपदिशति गुरुः अपि आलस्यरहितः गुरोः रक्षणं कुतः शिष्यस्य रक्षणम् अप्रतिपत्तेः विप्रतिपत्तेः इति अनवगमनं विरुद्धावगमनम् एताभ्यां शिष्यस्य रक्षणं शिष्यस्य मम रक्षणं भवतु इति अर्थः शिष्यदृष्ट्या गुरोः दृष्ट्या किं तत्र रक्षणम् इति चेत् गुरुः निरालस्यः उपदिशति तथा गुरुः रक्षणीयः यथा गुरुः निरालस्यः उपदिशति तथा रक्षणं नाम गुरोः अपि आलस्यं भवति इति दिस् इस् नाम वयं यदा पश्यामः हाउ ओपन अवर ट्रेडिशन वास् हाउ इवन गुरुस् कैन बी कॉम्प्लेसेंट तद् विषये अत्र उच्यते गुरुः पाठार्थं यदा आगच्छति सम्यक् पंक्ति अवलोकनं कृत्वा आगच्छेत् तेन तत्र संगतिः वक्तुं शक्या भवेत् नाम पूर्वस्य अस्य च कः सम्बन्धः अत्र कः संशयः तर्हि संशयस्य के पक्षाः सन्ति एतस्मिन् काः कोट्यः सन्ति व्हाट आर ऑल द वेरियस व्यू पॉइंट्स ऑन अ गिवन एस्पेक्ट एतत् सर्वं सः तत्र अवलोक्य सिद्धतां कृत्वा आगच्छेत् एतद् विना अहं तत्र गत्वा कक्षायामेव तत्र पङ्क्तिं दृष्ट्वा अर्थं वदामि इति कदापि न भवेत् वेद अनुमतिः तस्य नास्ति
इत्येव अत्र अस्ति। निरालस्यः गुरोः आलस्यं कुत्र भवति? आलस्यं बहुधा भवितुमर्हति। एकं यथा उक्तं सिद्धतायाम् आलस्यं भवति। कदाचित् पूर्व अवलोकनम् अकृत्वा आगच्छति चेत् सिद्धतायाम् आलस्यम्, आलस्येन कक्ष्यां विलम्बेन आगच्छति, अनन्तरम् इत्येवम् अन्यविध नानाविधानि आलस्यानि वयं चिन्तयितुं शक्नुमः। तस्मात् आलस्यम् इत्येतदपि विघ्न आवल्यां तत्र परिगृहीतमस्ति योगशास्त्रे। व्याधिस्त्यान संशय प्रमाद आलस्य अविरति भ्रांति दर्शन अलब्ध भूमिकत्व अनवस्थितत्वानि चित्त विक्षेपाः ते अंतरायाः इति योगशास्त्रेऽपि तस्य आलस्यस्य कार्यबाधकत्वं योगबाधकत्वं तत्र उक्तमस्ति। अतः गुरुः निरालस्यः भवेत्। गुरु इति वयं वदामः चेत् इट्स् एन् एक्साल्टेड् पोजिशन् इति यथा अस्ति तथैव गुरुः कथं भवेत् इत्यपि अत्र एक्स्पेक्टेशन् अपि अत्र रक्षितमस्ति। अतः गुरोः इदं रक्षणं भवति। एवं सः नौ अवतु इत्यस्य एतावान् अर्थः अस्ति। उभयोः अपि रक्षणं, शिष्याचार्ययोः उभयोः एतद्विधेन रक्षणं भवतु। एककालीनत्वम् उभयोः अपि रक्षणे सहभावः। अत्र सहभावः, सह इति वदामः खलु, एककालीनत्वम् एतद्वयं समानकाले भवेत् इत्यपि प्रार्थना। नाम शिष्यस्य इदं भवेत् रक्षणं, गुरोः रक्षणम् इदं भवेत्, एतत् उभयमपि रक्षणं युगपत् भवेत् इति। तन्नाम शिष्यः सम्पूर्णतया सिद्धः अस्ति, अप्रतिपत्ति विप्रतिपत्ति रहित बुद्धिः सन् सः सिद्धः विषयं ग्रहीतुं। गुरुः अलसः चेत् प्रयोजनं नास्ति। गुरुः अत्यन्तं सम्यक् सिद्धतां कृत्वा आगतवान्, सम्यक् अवलोकनं कृत्वा आगतः। शिष्यः बुद्धि तत्र रजोगुण तमोगुण भूयिष्ठा अस्ति। तत्र अन्यदपि अस्ति, अप्रतिपत्तिः, लैक ऑफ कॉम्प्रिहेंशन कदा आगच्छति? बुद्धिः यदा न चलति, तमः यदा आवृतं भवति, इनर्शिया तद् यदा भवति तदा अप्रतिपत्तिः। यत्किमपि उच्यतां न अवगम्यते तत् तमः सूचयति। विप्रतिपत्तिः नाम रजः, रेस्टलेसनेस। यदा त्वरया मनः इतस्ततः चलति तदा उच्यमानमपि सम्यक् न गृह्णाति, कदाचित् विरुद्धं गृह्णाति। तर्हि अप्रतिपत्ति शब्देन तमः, विप्रतिपत्ति शब्देन रजः च सूच्यते। तर्हि रजोगुण तमोगुण रहित बुद्धिः शिष्यः भवतु, नाम सत्वगुणयुक्त बुद्धिमान् शिष्यो भवतु इत्यपि इंगितः अर्थः अस्माभिः ग्रहीतुं शक्यते। भवतु अत्र वयम् अग्रे आगतवन्तः, एतद् उभयं गुरुशिष्ययोः यद् रक्षणं तद् युगपत् भवेत्। नाम उभयोः संयुक्तयोः करयोः एव वन्दनं यथा भवति, उभयोः करयोः ताडनेनैव करताडनं यथा सिद्ध्यति, रक्षणमेतद् उभयविधं गुरोः शिष्यस्य च युगपद् यदा संभवति तदा एव विद्यायाः लक्ष्यप्राप्तिः भवति। अन्यथा तत्र इतस्ततः भवति। the quality, so what ensures quality of knowledge transmission इति चेत् एतादृशं रक्षणम्। एतादृशं रक्षणमपि केन कालावच्छेदेन भवेत्? समान कालावच्छेदेन भवेत्। समाने काले उभयोः अपि भवेत् इति अनुभूय एते सर्वेपि मन्त्राः, नाम दीस् आर् आल् एजुकेशनल थिंकिंग इति उच्यते खलु। एजुकेशनल साइकोलॉजी, एजुकेशनल प्रिपेयर्डनेस इत्यादि तत्सर्वम् अत्र अंतर्भवति। सः इति पदमपि इस् नाट् अ पुश ओवर टर्म, एतदपि अत्यन्तं मुख्यम् इति अनेन ज्ञातं भवति। एवमेव इदानीं भुनक्तु सहना भवतु, सहनौ भुनक्तु इति। तत्र सः नौ अवतु, सः नौ भुनक्तु इति द्वितीयं वाक्यं। सः नौ इत्येतत् समानं, भुनक्तु इत्येतदेव अत्र नूतनं पदं। तर्हि तस्य विषये वयं पश्यामः। तत्र भुनक्तु इत्यस्य कः अर्थः? पालयतु इति। तथा भुनक्तु पालयतु इति। अस्य मन्त्रस्य भोजनकाले पठन भ्रम जनक निदानम् इदमेव पदम्।
तत्र भुनक्तु भोजनम् इत्यादि वयं शृणुमः खलु। तत्र कः धातुः इति चेत् भुजपालन अभ्यवहारयोः इति पाणिनि धातुपाठे अस्ति। भुज धातुः पालन अभ्यवहारयोः इति अर्थद्वये अस्ति। पालन शब्दं पालन अर्थः तु ज्ञायते, पालनम् इति, नरिशिंग इत्यादि। यथा पुत्र पिता पुत्रं पालयति नाम आहारादि दत्वा इत्यादि, सः अपि अर्थः अस्ति भुज धातोः। अभ्यवहारः इत्यपि अर्थः अस्ति भुज धातोः। अभ्यवहारः नाम खादनम् इत्यर्थः। तर्हि भुज धातुः पालनार्थेपि अस्ति, अभ्यवहारार्थे अपि अस्ति। परन्तु तत्र कश्चन विशेषः अस्ति। भुजो अनवने इति एकं सूत्रमपि अस्ति, पाणिनिसूत्रमपि अस्ति। नाम भुजधातुः परस्मैपदिनि यदा प्रयुज्यते, भुनक्ति भुनक्ति इति परस्मैपदी प्रयोगः यदा भवति भुजधातोः, तदा तत्र पालनम् इत्यर्थः। भुङ्क्ते इति आत्मनेपदी प्रयोगः यदा भवति तदा भोजनम् इत्यर्थः, खादनम् इत्यर्थः। स च विशेषः अर्थः तत्र, नाम एकः धातुः अर्थद्वयं, तस्य आत्मनेपदित्वम् अपि अस्ति, परस्मैपदित्वम् अपि अस्ति। आत्मनेपदी प्रयोगः यदा भवति तदा भुज धातोः भुङ्क्ते इति रूपं भवति, तस्य च भोजनम् इत्यर्थः भवति, खादनम् इत्यर्थः भवति। भुनक्ति इति यदा वयं तत्र परस्मैपदी प्रयोगं कुर्मः तदा पालनम् इत्यर्थः। राजा राज्यं भुनक्ति इति वयं यदा प्रयोगं कुर्मः तदा राजा राज्यं पालयति, पिता पुत्रं भुनक्ति इति चेत् पिता पुत्रं पालयति, आचार्यः शिष्यं भुनक्ति इति चेत् आचार्यः शिष्यं पालयति इत्यर्थः। तर्हि अनन्तरं वानरः फलं भुङ्क्ते इति वयं यदा प्रयोगं कुर्मः आत्मनेपदिनि, स फलं खादति इत्यर्थः। शिशुः चाकलेहं भुङ्क्ते इत्यादि वयम्, अथवा अतिथिः पायसं भुङ्क्ते, तर्हि तस्मिन् यदा आत्मनेपदी तदा खादनं, यदा परस्मैपदी तर्हि पालनम्। अत्र तु भुनक्तु इति तत्र लोट्लकारः अस्ति, परस्मैपदी रूपमस्ति, अतः पालयतु नाम व्याकरणदृष्ट्या अपि वेदे अपि नाम वेद संप्रदायतः अपि तत्र भुनक्तु भुनक्ति एतत् सर्वं परस्मैपदी रूपं। भुङ्क्ताम् इति भवेत्, यदि तत्र आत्मनेपदी तत्र भोजनम् इति अर्थः यदि स्यात् तर्हि सहना भुङ्क्ताम् इति सहनौ भुङ्क्ताम् इति तादृशं किञ्चित् प्रयोगः तथा भवेत्, तथा नास्ति। तस्मात् कारणात् एकं व्याकरणदृष्ट्या, द्वितीयं तत्र भाष्यसम्प्रदायदृष्ट्या अपि अत्र पालनार्थः एव इति अस्माभिः तत् गृहीतव्यम्। परन्तु जनाः तत्र भुजधातुं दृष्ट्वा साक्षात् अत्र भोजन अर्थः अस्ति इति गृहीत्वा भोजनसमये अपि पठन्ति। कदाचित् दोषः न स्यात्, परन्तु नाम तत्र भोजनकाले अपि अस्मान् रक्षतु, भोजनकाले अपि अस्मान् पालयतु इति अर्थग्रहणे क्षतिः नास्ति, परन्तु उद्दिष्टं तत् नास्ति इत्यपि अवगन्तव्यम्। तत् एतेन अनन्तरम् अत्रत्य काण्टेक्स्ट् यदा वयं पश्यामः, एतत्तु अध्ययनवेलायां गुरुशिष्ययोः पालनम् इत्येतत् तत् अस्माभिः गृहीतव्यं। तत् भाष्यावलोकनेन किञ्चित् विवेचनेन मन्त्रार्थचिन्तनेनैव एते सर्वेपि अंशाः स्पष्टीभवन्ति सम्प्रदायतः। नाम शास्त्रे एतत् सर्वम् अस्ति, अस्माभिः उद्घाट्य द्रष्टव्यं, तावदेव एतत् सर्वं स्पष्टीभवति। अन्यदपि वदामि, तर्हि भोजनकाले ये केचित् वदन्ति चेत् एनं मन्त्रं, हे न भवान् दोषेण वदन्नस्ति, स्थगयतु, न स्थगयामः। नाम यथा उच्यते जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् इति गीतायां यदुक्तम्, अन्यत्र सः मन्त्रं न पठति, किमपि तत्र स्तोत्रं वा श्लोकं वा किमपि न वदति, भोजनकाले सहना भवतु इति वदति, वदतु नाम। अतः तत्र वयं प्रेरयामः, चिन्ता नास्ति। परन्तु अग्रे विद्वत्त्वं
कार्यनिवारकं न भवेत्, नाम सत्कार्यनिवारकं न भवेत्। विद्वत्वं यद् वयं जानीमः तेन जनान् वयं वक्तुं शक्नुमः, परन्तु क्रियमाणं कार्यं क्रियमाणात् कार्यात् जनान् विरतान् न कुर्मः इति गीतायाः इदं वचनम् अस्माभिः अवश्यमेव स्मर्तव्यं। परन्तु in a gentle way we can in individual capacity we can tell people अब कार्यात् विरतिं वयं न कारयामः इत्यपि सापि शास्त्रप्रथा एव गीतायाम् उक्तमस्ति। अतः सः भुनक्तु पालयतु, अत्रापि पालनं द्विधा, शिष्यस्यापि गुरोः अपि। अत्र पालनं नाम किम्? आचार्यः सायणः स्वयं वदति, उपदिष्टार्थग्रहणेन मम अविद्या यथा निवर्तेत तन्निवृत्तिं पश्यन् आचार्यः यथा परितुष्यति तथा पालनम् उत्तरकालीनं प्रथमं प्रार्थ्यते। तन्नाम पालनं नाम किम् इति चेत् अविद्या निवृत्तिः। अविद्यायाः निवृत्त्या मां पालयतु भगवान्। नाम यदा बोधनं भवति, नाम कदाचित् मम अप्रतिपत्तिः विप्रतिपत्तिः न स्यात्, विषयं गृहीतवान् स्याम्, परन्तु तस्य बोधः नोत्पन्नः स्यात्। तन्नाम intellectually I might have understood, but I might not have grasped it, so that I am freed from the ignorance completely. तथा कदाचित् न स्यात्। नाम नैषधीयचरिते अपि इदम् उच्यते, अधीति बोधाचरण प्रचारणैः दशाश्चतस्रः प्रणयन्नुपाधिभिः चतुर्दशत्वं कृतवान् कुतः स्वयं न वेद्मि विद्यासु चतुर्दश स्वयम् इति श्लोकः अस्ति। नलमहाराजः तस्य ज्ञानं कीदृशम् इति चेत् तस्य अध्ययनं कथमभूत् इति विषये विवरणवेलायाम् अधीति बोध आचरण प्रचारणैः विद्यायाः दशाचतुष्टयं कृतवान् इति। अधीतिः नाम यथा वयम् अवलोकितवन्तः अप्रतिपत्ति विप्रतिपत्ति रहिततया गुरोः सकाशात् ग्रहणम् अधीतिः। अनन्तरं बोधः, बोधः इत्युक्ते सम्यक् अवगमनं, नाम ग्रास्पिंग इट, इम्बाइबिंग इट and once for all attaining a great clarity, सः बोधः एन्लैटन्मेंट इति उच्यते। एन्लैटन्मेंट नाम बुद्धस्य अथवा मोक्षदायक बोधः इति न। एकं शास्त्रं तथा अधीतं मया यत् तद्विषये एकेपि प्रश्नाः स्युः, अहं सम्यक् तस्य उत्तरं न केवलं फ्रॉम एन इंटेलेक्चुअल प्लेन बट अ डीपर अंडरस्टैंडिंग आई हैव गेन्ड, सः बोधः इत्युच्यते। अनन्तरम् आचरणं नाम यम् अर्थम् अहं सम्यक् बुद्धवान् अस्मि तत् जीवने आनयनम्, अनन्तरं तस्य प्रचारः इति चतस्रः दशाः विद्यायाः भवन्ति। अत्र अविद्या निवृत्तिः इत्येषा द्वितीया दशा बोधः इत्युच्यते। सो इंटेलेक्चुअली आई हैव ग्रास्प्ड इट, एग्जाम परीक्षादिकं लेखितुं शक्नोमि। बोधः तथा स्यात् येन मम अविद्या निवृत्ता, सर्वात्मना तद्विषयकम् अज्ञानं निवृत्तम्। विशेष्य अस्मिन् संदर्भे उपनिषत् संदर्भे ब्रह्म विषयक कुतूहलं नष्टम् इत्यर्थः। तन्नाम तद् योगसूत्रेपि तत्र अस्ति, तत्र आत्मभाव भावना निवृत्तिः इति तत्र योगसूत्रे चतुर्थपादे उल्लिख्यते। नाम आत्मा अस्ति वा नास्ति वा इत्यादि संशयः गतः, आत्मा अस्ति एव इति कश्चन डीपर इन्नर रेसोनेन्स तद् आगतं, सः बोधः इति उच्यते। नाम सा प्रक्रिया एकदा एव न भवति। नाम इदानीं मां कश्चन पृच्छति अथवा भवतः सर्वान् जनाः पृच्छन्ति चेत् आत्मा अस्ति वा नास्ति वा इति चेत् वयं वदामः आम् आम् आत्मा अस्ति, चैतन्यरूपः आत्मा। कथं वदामः? केवलं संप्रदाय विश्वासबलेन वयं वदामः। इस् देयर अ पर्सनल परसेप्शन और काइंड ऑफ एन अनुभूति इन दैट रिगार्ड? नास्ति। तावत् कन्विक्शन वयं किंचित इतोपि सर्फेस स्क्रैच कुर्मः चेत् मनसि इतोपि दृढता न भवति। सः बोधः इति उच्यते यत्र डीपर कन्विक्शन, सम्यक् विषयग्रहणं, सः बोधः इति उच्यते। अतः अविद्या निवृत्तिद्वारा नाम विषयग्रहणेन अविद्या निवृत्तिः यद् भवति तदेव पालनं। तर्हि भगवान् मां पालयतु इति चेत् मम ज्ञानं let it not merely remain in an intellectual plane, let it transform into a level by which I
I have had glimpses of the truth or reality. Iti tata avidya nivritti. Nama partial avidya nivritti hai arambhe. Sarvatmana avidya nivritta chet moksha hai. Ataha, so let me get glimpses of that clarity. Iti tat शिष्यः प्रार्थयते अन्ततः सम्पूर्णतया मम अविद्या निवृत्तिः भवेत् तदपि प्रार्थना नाम पालनं नाम किं कश्चन शुनकः आगच्छति तत्र पिता तिष्ठति इति चिन्तयन्तु शुनकं वारयति तदा पुत्रः पालितः इति वयं वक्तुं शक्नुमः अनन्तरं सः तत्र पितुः अंके सम्यक् स्थापितः शुनकात् वारितः अत्र एवमेव अविद्या मां पीडयितुम् आगच्छति अविद्यां विनिवार्य मां पिता पालयतु इति नाम तथा तेन उदाहरणेन अस्माभिः एतस्य समत्वं ग्रहीतव्यं भगवान् तथा अनुगृह्णातु येन आचार्योपदेशेन केवलं मम विद्याग्रहणं न भवेत् अविद्या निवृत्तिरपि भवेत् इति प्रार्थना तर्हि गुरोः पालनं किम् एतत् शिष्यस्य प्रार्थना गुरोः पालनं किम् अत्र तन्निवृत्तिं पश्यन् आचार्यः यथा परितुष्यति आचार्यस्य मनसि तृप्तिः भवति मम उपदेशेन अयं छात्रः विषयं गृहीतवान् न केवलं गृहीतवान् तस्य बोधमपि प्राप्तवान् इति यदा आचार्यः पश्यति पश्यति नाम किम् इति चेत् केवलम् आन्सर् शीट् मध्ये 39 out of 40 or 49 out of 50 99 out of 100 तेन सः आचार्यः परितुष्यति वा आचार्यः कदाचित् नाम एतादृश अनुभूति संबद्ध विद्यायाम् आचार्यः तथा न परितुष्यति सः अनुभूतिं प्राप्तवान् इति यदा आचार्यः तम् अनुभवं विन्दति तदा आचार्यस्य पालनम् अन्यथा आचार्यस्य मनसि आतङ्कः भवति अत्र ऐ थिंक उपदेशसाहस्री इति चिन्तयामि को गुरुः अथवा प्रश्नोत्तर रत्नमालिका आचार्याणाम् आचार्य शङ्करभगवत्पादानां को गुरुः अधिगत तत्त्वः शिष्यहिताय उद्यतः सततं शिष्यहिताय उद्यतः आचार्यः सः नाम आचार्यः भवति यः शिष्यहिताय सर्वदा तत्र बद्धकटिः इत्यर्थः नाम मम छात्रस्य अविद्या निवृत्तिर्भवेत् अविद्या निवृत्तिर्भवेत् अविद्या निवृत्तिर्भवेत् इति तस्य मनसि काचित् कातरता भवति तादृश वेदना व्यथा एकः तत्र अविद्या निवृत्तिं प्राप्तवान् मम जीवने कृतकृत्यता अनुभूता तदेव तादृश आतंक निवारणम् अस्य अविद्या निवारणं चेत् अस्य आतंक निवारणम् आचार्यस्य मनसि गृहीतवान् सः विद्यामिति रामकृष्ण परमहंसः तथा प्रतीक्षमाणः भवति इति अद्य सूर्यः अस्तङ्गतः अधुनापि मम शिष्याः नागताः इति तस्य पीडा प्रतिदिनं सः प्राप्तबोधः परन्तु विवेकानन्दादयः यावता न प्राप्तवन्तः विवेकानन्दः ब्रह्मानन्दः तुरीयानन्दः इत्येते सर्वे यावता न आगताः तावत् पर्यन्तं तस्य मनसि व्यथा अते यदा आगत्य विषयान् गृहीतवन्तः तदा तस्य मनसि महान् सन्तोषः इति एवमेव बहूनि उदाहरणानि सन्ति गुरुः शिष्यस्य प्रगतिं दृष्ट्वा सन्तुष्टः इति तत्र सदाशिव ब्रह्मेन्द्राणां जीवने अपि इयं कथा श्लोकरूपेणैव श्रूयते सदाशिव ब्रह्मेन्द्राः अवधूताः नाम अत्यन्तं श्रेष्ठाः तेषां गुरवः परमशिवेन्द्र सरस्वती स्वामिनः ते काञ्चीमठस्य अधिष्ठातारः आसन् 50 षट्पञ्चाशत् वा 54 वा तस्य पीठाधिपतयः आसन् तदा जनाः आगत्य उक्तवन्तः पश्यतु भवतः शिष्यः सदाशिव ब्रह्मेन्द्रः सर्वत्र सः उन्मत्तवत् सञ्चरति इह शिष्यः तवेति लोकस्य वचांसि शृण्वन् परमशिवेन्द्र सरस्वती स्वामिनम् आगत्य जनाः भवतः शिष्यः उन्मत्तवत् सञ्चरन् अस्ति इतस्ततः वस्त्रहीनः सन् किमपि प्रलपन् सः लोके जनपदे सर्वत्र अटति सः इति उन्मत्तवत् सञ्चरति इह शिष्यः तवेति लोकस्य वचांसि जनानां वचः शृण्वन् गुरोः किं जातं शिष्यम् आहूय तथा सञ्चारः न कर्तव्यः एकत्र उपविश्य ध्यानं करोतु इति वक्तुम् उद्दिष्टं वा जनाः तथा चिन्तितवन्तः परन्तु
गुरुः किम् उक्तवान्? खिद्यन्नुवाचास्य गुरुः पुराहो उन्मत्तता मे नहि तादृशीति इति। नाम तस्य गुरुः खेदं प्राप्तवान्। कस्मिन् विषये खेदं प्राप्तवान् इति चेत् तादृशम् औन्मत्यं मम न आगतं खलु इति। नाम सः निवृत्त अविद्यः, तस्मात् सदाशिव ब्रह्मेन्द्रात् पूर्णतया अविद्या निवृत्ता, तस्मात् सः तत्र उन्मत्त प्रमत्तवत् सः संचरति। भाष्ये शाङ्करभाष्ये अपि अस्ति इदं वचनं। तस्य लोकविषये चिन्ता एव नास्ति, आत्मानुभूतौ अधिष्ठितः अभूत्। तादृश औन्मत्यं मम नास्ति खलु, अहम् अत्र मठे पीठे उपविशन् अस्मि खलु इति नाम मनसि परितोषः, ममापि तादृशी स्थितिः भवेत् इति तस्य प्रार्थना। तर्हि योऽयं परितोषः आचार्यस्य शिष्यस्य अनुभूतिं पश्यन् तदेव भुनक्तु। तादृशीं स्थितिं मह्यं प्रयच्छतु अविद्यानिवृत्तिं, तेन मम आचार्यस्यापि मनसि तत्र तृप्तिः यथा भवेत्। एकः तत्र शान्ता महान्तो निवसन्ति सन्तः वसन्तवल्लोकहितं चरन्तः तीर्णा स्वयं भीम भवार्णवं जनान् अहेतुनान्यानपि तारयन्तः। बहवः तारयन्ति, गुरवः बहवः संसारसागरं तारयन्ति शिष्यान्। अतः एकः समुत्तीर्णः इति यदा पश्यति गुरुः, तदा सः परितुष्टः भवति। तादृशं पालनं, सी औट्कम् ऑफ एजुकेशन इति वयं वदामः खलु। इफ दिस इज सहना भवतु इज प्रोसेस ऑफ एजुकेशन, दिस इज औट्कम् ऑफ एजुकेशन। तत् तत्र and a very sequential and outcome of education not only for the student. Now सामान्यतः इदानीं education outcome it is measured only for the student. कथं सः अंकान् प्राप्तवान्, कुत्र प्लेसमेंट प्राप्तवान् इत्यादि एव पश्यति। तत्र गुरोः अपि पाठकस्यापि तत्र outcome should be measured इति अत्र उल्लिखितं यदस्ति तत् भारतीय ज्ञान परंपरा इति वयं यदा वदामः IKS इति वदामः, तस्य संपूर्ण चिन्तनम् एजुकेशन विषये परिपूर्ण चिन्तनं यदस्ति तत् केवलं वाक्यद्वयं। Maybe more experienced educationalists can add more ideas to this, more layers of meanings can be unearthed. But सामान्यतः एतौ समीचीनौ अर्थौ, अतः सहना भवतु सहनौ भुनक्तु इति वयं द्रष्टुं शक्नुमः। भवतु अग्रे सः वीर्यं करवावहै। अग्रे किम् अस्ति, अवशिष्टम् अस्ति वा किमपि? विद्या प्राप्ति विषये इति चेत् बहु अस्ति। तद् उच्यते सः वीर्यं करवावहै इति। उक्त प्रयोजन सिद्ध्यर्थम् उभौ परस्परं सः विद्यायां वीर्यं स्वप्रयोजन सामर्थ्यं करवावहै इति। अत्र किम् इति चेत् उपरि उत्तमम् उद्देश्यम् उक्तमस्ति। विद्यायाः प्रासेस् किं भवेत्, अनन्तरम् औट्कम् किं भवेत् इति एतद्वयं सम्यक् उक्तमस्ति। तत् केवलं किं मनोरथेन सिद्ध्यति वा, केवलं संकल्पेन सिद्ध्यति वा, केवलं वयं चिन्तयन्तः सहना भवतु सहनौ भुनक्तु इति उपविश्य चिन्तयामः तेन भवति वा इति चेत् न भवति। कार्यं कर्तव्यं। वीर्यं करवावहै नाम स्वप्रयोजनं सामर्थ्यं, स्वप्रयोजन सामर्थ्यं। स्वस्य प्रयोजनं किं? पूर्वमुक्तं नाम गुरो अप्रतिपत्ति विप्रतिपत्ति शिष्यस्य, अनन्तरं अविद्या निवृत्तिः शिष्यस्य, निरालस्यता गुरोः, अनन्तरं परितोषः गुरोः। एतत् प्रयोजनानि। तत्र एतादृश प्रयोजनानि यथा सिद्ध्येयुः तथा तत् सामर्थ्यं प्राप्तव्यं। तदेव वीर्यं। सामर्थ्यं नाम तद् यथा विकसेत् तथा क्रियापरत्वं। तत्र करवावहै इति पदप्रयोगः कृतः अस्ति, कृ धातुः। तस्मात् तत् कार्यं कर्तव्यम्। एतत् प्रयोजन सिद्ध्यर्थं यत् कार्यं सोद्वेगं क्रियते तद् वीर्यं करवावहै। यथा अस्माकम् अभिलषितं प्रयोजनं सिद्ध्येत् तत् सामर्थ्यं यदस्ति तद् वीर्यं तत् करवावहै, तत् कुर्मः इति। नाम संकल्पेन न अलम्। तदर्थं हठयोग प्रदीपिकायामपि वाक्यानि श्रूयन्ते। क्रियैव कारणं सिद्धेः न वेषधारणं सिद्धेः कारणं न च तत् कथा।
क्रियैव कारणं सिद्धेः गुरुवत् वेषधारणं शिष्यवद् वेषधारणं सिद्धिकारणं न भवति क्रिया एव कारणं सिद्धेः इति। तर्हि यद्यद् तदनुकूलक्रियाः याः कर्तव्याः तत्र वीर्यं करवावहै, तत्र तदुद्देश्यं यथा प्राप्नुयात् तथा सोद्वेगं तत्सामर्थ्यं यथा अस्माकं सिद्ध्येत् तथा वयं कार्यपराः भवामः, योजनाः करणीयाः। गुरुः तत्र कार्यं कृत्वा नाम तत्र सोद्वेगं तत्र किं वदामः तत्र इन्स्पिरेशन् पर्स्पिरेशन् इति। इन्स्पिरेशन् कदाचित् एतैः वाक्यैः लभ्येत, परन्तु पर्स्पिरेशन् अपि भवेत्, कार्यं सम्यक् कुर्यात् इति। तदपि कथं भवेत्, सः परस्परं मिलित्वा तदपि समानकाले in consonance with each other, let us put into practice towards those desired goals. Militva vayam sodvegam vayam etadartham karyaparaha bhavamaha iti tritiya amshaha. Tatra an element of work with force towards that urge. Prayaha viryam iti padasya atra urge iti kadachit. Without that urge, that driving force, tat karyam na siddhyati. Atah tadrisham अर्ज सहित विद्यायाम् एतद् विद्या प्राप्त्यर्थं यद् अर्ज आवश्यकं तत् अत्र वीर्यं तत् पदेन उच्यते। सः वीर्यं करवावहै। अनन्तरं तेजस्वी नौ अधीतमस्तु, तेजस्वी नौ अधीतमस्तु तस्मिंश्च सामर्थ्यकरणे यः एषः उपायः सः प्रार्थ्यते। नौ एकः उपायः नाम तत्र यथा वयं पूर्वोक्तान् उद्देश्यान् प्राप्नुयाम तदर्थम् उपायः अत्र उच्यते। कः उपायः इति चेत् नौ गुरुशिष्ययोः आवयोः यदधीतं ग्रन्थजातं तत् तेजस्वी स्वार्थप्रकाशकम् अस्तु इति। अयं कश्चन विशेषः। न कदाचित् जटिलेषु विषयेषु बहु मैथमेटिक्स फिजिक्स इत्यादि यथा मटीरियल साइंसेस मध्येपि कॉम्प्लिकेटेड एस्पेक्ट्स भवन्ति, एवमेव आत्मविद्या अपि तादृशी एव। नाम यत् आत्मत्वेन जानाति तद् आत्मा न, तत् चैतन्यं किञ्चित् भिन्नं। यत् चक्षुंषि न पश्यति, यत् श्रोत्रेण न शृणोति येन श्रोत्रं शृणोति इत्यादि उच्यते। यस्य श्रोत्राभ्यां श्रवणं कर्तुं न शक्यते, येन श्रोत्राणि स्वकार्यं कुर्वन्ति येन चैतन्येन इति, तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते इत्यादि। अनन्तरं पुनः केनोपनिषदि यस्यामतं तस्य मतं, मतं यस्य न वेदसः अविज्ञातं विजानतां विज्ञातम् अविजानतां। यः न जानाति सः जानाति, यः जानाति सः न जानाति। यस्य अमतं तस्य मतं, यः न अवगच्छत् न ज्ञातम् इति वदति सः जानाति ब्रह्मतत्त्वं, यः ज्ञातम् इति वदति सः प्रायः न जानाति। अविज्ञातं विजान इत्यादि नाम जटिलाः अंशाः भवन्ति। यथा मटीरियल साइंसेस मध्ये तथा सन्ति, एवमेव आत्मविद्या इतोपि कठिनतरा। तस्मात् तर्हि किं भवति मीन्स intellectual pursuits should end at a particular point and then the knowledge should reveal itself on its own. So अस्माभिस्तु प्रयत्नः सम्यक् करणीयः। प्रत्यक्ष अनुमान आगमैः आगमभूतैः प्रमाणैः सम्यक् अस्माभिः प्रयत्नः करणीयः विषयग्रहणार्थम्। अनन्तरं श्रवणं मननं निदिध्यासनम् इत्येतैरपि उपायैः सम्यक् प्रयत्नः करणीयः। प्रयत्नं कृत्वा अन्ते यमैवैष वृणुते तेन लभ्यः तस्यैष एव विवृणुते तनूं स्वाम् इत्यपि कठोपनिषद् वाक्यम्। अन्ततः with human efforts यद्यत् कर्तुं शक्यते एतत् ज्ञान प्राप्त्यर्थं सर्वं मया कृतम् अस्ति। Now I अहम् आत्मानं शरणं गतः, स्वयं स्वात्मानं बोधयतु इति, तथा प्रार्थना अन्ते कर्तव्या। सः उपायः नाम ज्ञानं प्रति तत्र
शरणागतिः अस्माभिः करणीया, तदपि करणीया। नाम केवलं शरणागतिः न, आरम्भे मया यथा उक्तं श्रुतिः युक्तिः अनुभूतिः एतद्द्वारा प्रयत्नः करणीयः। श्रवणं मननं निदिध्यासनं प्रत्यक्षम् अनुमानम् आगमः एतैः सम्यक् मनः संस्कर्तव्यम्। शास्त्राचार्य उपदेश संस्कृतं मनः सम्यक् करणीयम्। तथापि विषयः आत्मविषयः विशिष्य न बुध्यते। तदा अन्ते कदाचित् यदा वयं वित् अर्नेस्ट् प्रेयर्, नाम एतत् मम वस्तुतः अवगतं भवतु इति अर्नेस्ट् प्रार्थनां वयं कुर्मः, तदा स्वयं ज्ञानं स्वयं स्वात्मानं प्रकटयति। स्वार्थ प्रकाश, लेट् द नॉलेज रिवील इट्सेल्फ टू मी इति प्रार्थना अपि अध्ययन वेलायाम् आवश्यकी। एषा विनम्रता अपि, इट्स नॉट दैट नाम सामान्यतः in our scholarly academic realm vayam kim vadamah, ha this is not logical, this is not appropriate, this is not proper, vayam reject kurmah, bahun vishayan निराकुर्मः। परन्तु आत्मविद्यायां किम् अस्ति इति चेत् वयं सप्रश्रयं प्रयत्नं कृत्वा अन्ते प्रार्थनां कुर्मः, यू प्लीज रिवील योurself to me इति। तदेव यमेन नचिकेतसे तदेव उक्तं, यमेवैष वृणुते तेन लभ्यः। द वन हू earnestly prays to attain this knowledge, तेन लभ्यः, by him this knowledge will be attained, not before, means suddenly केवलं प्रार्थनया न चलति। पूर्वं यथा मया उक्तं, I am reiterating it, सर्वमपि कृत्वा प्रार्थना अपि योजनीया। तदा किं भवति इति चेत् नौ यद् ग्रंथ जातम् उपनिषद रूपेण यः ग्रंथ समूहः जातम् इति शब्दस्य समूहः इत्यर्थः। ग्रंथ समूहः दश उपनिषदः अपि अधीताः वा? आम् अधीताः। भाष्य पुरस्सरम् अधीतं वा? अधीतं। गुरोः सकाशात् अधीतं। परन्तु आत्मज्ञः वा भवान्? न। तर्हि किमर्थं न? सर्वमस्ति, वाक्यार्थ सदस्सु अहं विचारमपि मण्डयितुं शक्नोमि, परन्तु मम तत्र प्रार्थना नास्ति यत् हे आत्मन् स्वात्मानं प्रकटयतु इति। मम कश्चन अहङ्कारः अस्ति यत् अहं सर्वं चिन्तितवान् खलु, किमर्थं नावबुध्यते इति। बुद्ध्या ग्रहीतुं न शक्यते। स्वयमेव स्वात्मानं प्रकटयतु इति प्रार्थना अपि भवेत् इति। तदा तद् ज्ञानं तेजस्वी भवति। इट विल illuminate our mind on its own when एतादृश अध्ययन प्रयत्नस्य अन्ते पूर्वं वीर्यम् इति उक्तमस्ति। Put in all the effort and then have this prayer also, that let the knowledge reveal itself to me iti। नाम in search of knowledge एतादृश विनम्रता अपि वाक्ये अस्ति। एवं 3-4 components, सहनौ अवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्वी नौ अधीतमस्तु। एतन्मध्ये एकः विघ्नः मा भूत्। को विघ्नः? द्वेषः मा भूत्, मा विद्विषावहै। So these are the 4 steps of learning: protection, पालनं, वीर्यं, प्रार्थना। चत्वारि सोपानानि उक्तानि। तत्र विघ्नरूपेण किं भवेत्? द्वेषः कदाचित् भवेत्। कयोः मध्ये? गुरुशिष्ययोर्मध्ये। तदपि वाक्येन अनेन उक्तमस्ति, आवां च परस्परं द्वेषं मा करवावहै। अत्रापि तत्र द्वयोः अपि द्वेषः भवति इति उक्तमस्ति। केवलं शिष्यस्य द्वेषः न, गुरोः अपि कदाचित् शिष्यस्य विषये द्वेषः भवति, तदपि उक्तमस्ति। सो इट इज अ डेमोक्रेटिक टू साइडेड। वयं सर्वे मनुष्याः, गुरुः अपि मनुष्यः, शिष्यः अपि मनुष्यः। द्वयोर्मध्ये उभयोरपि तत्र रागद्वेषादिकं भवितुमर्हति। अतः गुरोः कः द्वेषः, शिष्यस्य मनसि कः द्वेषः, एतदपि व्याख्याने उक्तं। गुरुणा न सम्यग् व्याख्यातमिति शिष्यस्य अपरितोषः द्वेषः। नाम दिस टीचर हैज नॉट टॉट मी वेल, सः न सम्यक् न पाठितवान्, मह्यं सम्यक् न पाठितवान्, अन्येभ्यः सम्यक् पाठयति, मां न सम्यक् पाठयति, समग्रतया सम्यक् न पाठयति, अथवा ही इज partial towards me, he is not teaching me properly इति शिष्यस्य अपरितोषः, lack of satisfaction in the shishya
that this teacher has not taught well iti. Ataha saha dveshaha tatha शुश्रूषा न समीचीना इति गुरोर अपरितोषः एतस्य शुश्रूषा एव नास्ति गुरुः अपि शिष्यस्य विषये द्वेषं कुर्यात् एषः श्रोतुमेव न इच्छति कदाचित् अन्यमनाः भवति अन्यत्र मना अभूवम् इति नाम सामान्यतः विद्यालयेषु वदन्ति किल फिजिकली प्रेजेंट मेंटली एब्सेंट बहुधा एषः फिजिकली प्रेजेंट मेंटली एब्सेंट भवति तर्हि किं पाठयामि एनम् इति गुरुः अपि कदाचित् द्वेषवान् भवति तर्हि तदुभयं मा भूत् इत्यर्थः इति नाम गुरोः मनसि अपि द्वेषो मा भूत् शिष्य तदपि अत्र सर्वत्रापि मिलित्वा एव गुरुः द्वेषवान् शिष्यः समीचीनः शिष्यः द्वेषवान् गुरुः समीचीनः उभयमपि न फलति तर्हि उभयोः अपि उभयविधद्वेषाभावः सिद्ध्यतु इति प्रार्थना इति एवं पञ्चविषयाः अस्मिन् मन्त्रे उक्ताः अनन्तरं प्रणवशान्तिशब्दाः पूर्ववद् व्याख्येयाः नाम प्रणवपूर्वक ओम शान्ति शान्ति शान्तिः इति अस्ति खलु पूर्वं यथा उक्तम् आध्यात्मिक आधिदैविक आधिभौतिक शान्तयः भवन्तु इति तदपि प्रार्थ्यते गुरुशिष्ययोर्मध्ये एते पञ्च अंशाः नाम प्रोसेस् अनन्तरम् औट्कम् the effort that has to be put in. Fourth, there is an earnest prayer to achieve that knowledge and absence of kleshas, afflictions or kind of hatred among teacher and the student. Etat pancha yatra asti. Anantaram, of course, adidevika, adibhautika, adhyatmika vishayaha. So 5 plus 3, 8. Ashta amshaha sahanavavatu iti asmat mantrat shantyartham. Shantyartham अस्माभिः प्रार्थनीयाः I'm just one point उक्त्वा समापयामि अत्र उभौ इति उक्तमस्ति तर्हि सामान्यतः wherever there are two relationship is involved गुरुः शिष्यः पतिः पत्नी इत्येवम् अनन्तरं कुटुम्बस्य सदस्याः एम्प्लॉयर एम्प्लॉयी इत्येवं किंचित एक्स्ट्रापोलेट करणीयं चेत नाम एप्लिकेशन वाइडन करणीयं चेत सो दीस 8 aspects can be applied wherever there are two individuals involved परस्परं सह इति यत्र यत्र सहभावः अस्ति संघटनं वा भवतु मिलित्वा वयं कार्यं कुर्मः तत्र एते 8 अंशाः नाम लोकसेवार्थं संस्कृतसेवार्थं वयं मिलित्वा कार्यं कुर्वन्तः स्मः तत्र एते 8 अंशाः क्लेशः अस्ति प्रगतिः नास्ति दोषः जायमानः अस्ति हाउ टू अंडरस्टैंड एते 8 अंशाः चेक लिस्ट वयं कर्तुं शक्नुमः कुत्र समस्या इति वयं टू नोट डाउन सो इन इंटरपर्सनल रिलेशनशिप्स यत्र यत्र अस्ति अकाडेमिक सिनारियो मध्ये एम्प्लॉयमेंट सिनारियो अनन्तरं फैमिली सिनारियो तत् यत्र यत्र सह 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 इत्यस्ति तत्र सर्वत्रापि we can calculate or kind of use these 8 as pointers or parameters to understand, to locate the problem and solve it. It is one direct application of Sahanava, wider application, not only in the academic scenario, in a wider world, day-to-day life, various walks of life. Tatra api asmabhi chintayitum shakyate. Ityetavadukva atra sthagayami. केऽपि प्रश्नाः चर्चा अस्ति चेत् श्रोतुमिच्छामि महोदय नौ पदस्य व्युत्पत्ति किम् नौ इति तत्र अस्मत् शब्दस्य एव एकं रूपम् अहम् आवां वयं मां मा आवां नौ अस्माकं आवाम् इत्यस्य आल्टर्नेटिव् रूपम् मम मे इति उच्यते खलु मम इति मे इति उभयमपि नाम वैकल्पिकं रूपम् एवम् आवाम् इत्यस्य आल्टर्नेटिव् रूपं नौ इति भवति व्याकरणे अस्ति अस्मत् शब्दं कृपया पश्यतु तत्रैव अस्ति आवयोः इत्यत्रापि अस्ति आवयोः नौ अस्माकं नः इति विभक्ति अनुसारम् अस्माभिः तत्र विपरिणमय्य अस्माभिः द्रष्टुं शक्यते धन्यवादः महोदय द्वितीय
वाक्ये द्वितीयवाक्ये सहनौ भुनक्तु भवता धातोः परस्मैपदिनः रूपं स्वीकृत्य व्याख्यानं कृतं विवृतं। मया चिन्तितं यत् भुङ्क्ते इति स्वीकुर्मः चेत् आत्मनेपदित्वं स्वीकुर्मः चेत् वयं सः भुङ्क्ते नौ सः भुङ्क्ते अत्र स्वीकुर्मः चेत् इति भवेत् हा भुङ्क्तां हा भुङ्क्तां स्वीकुर्मः लोट् चेत् लकारे खणशः बोधं भवति सम्पूर्णं जीर्णी करोमि शिष्यः वदति अहं सम्पूर्णं जीर्णीकरोमि बोधरूपेण खणशः मम अन्तर्गतः भवति शिष्यस्य पक्षात् गुरुः सन्तुष्टः भवति परितुष्टः भवति किमर्थं चेत् सः दाता अस्ति सः ज्ञानं ददाति मिलित्वा भुङ्क्तां ततः सम्पूर्णं जीर्णीकृत अवगमनं सम्यक् भवति तदा गुरोः सन्तोषमपि भवति इति वक्तुं शक्नुमः इति चिन्तयामि। युक्तं चिन्तनं महोदय, परन्तु अत्र शास्त्रे एव तत्र एवं मार्गद्वयं कल्पितमस्ति। पालनार्थः अपि अस्ति, तत्र भोजनार्थः अपि अस्ति। नाम भोजनार्थस्य गौणम् अर्थं भवान् एवं विवृणोति, नाम दिस् केन् आल्सो इम्प्लै दिस् इति वदति, परन्तु पालनार्थः मुख्यार्थः एव दत्तः अस्ति यदि परस्मैपदिनि। तस्मात् नाम यदा नाम मुख्यमर्थम् उक्त्वा अयमपि ध्वनिः भवितुमर्हति इति वक्तुं शक्नुमः। धन्यवादः। साधु आसीत् महोदय, उपकारः व्याख्यानम् अस्माकं। धन्यवादः। धन्यवादाः। वयं तर्हि कक्षायाः समाप्तिं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः।